सत्यनिष्ठता। कश्चन राजा तस्य मन्त्री वृद्धः। वृद्धस्य मन्त्रिणः उत्तराधिकारित्वेन योग्यः तरुणः चेतव्यः इति अचिन्तयत् राजा। एतत् कार्यं वृद्धाय मन्त्रिणे एव अर्पितं तेन। मन्त्रिणा उद्घोषणद्वारा युवकाः निमन्त्रिताः। बहवः युवकाः मन्त्रिस्थानप्राप्त्यर्थम् आगताः। तेषु 4 चिताः अभवन्। एतेषु कोऽपि एकः चेतव्यः आसीत् मन्त्रिणा। मन्त्री 4 अपि तरुणान् आहूय एकैकस्मै एकैकं बीजं दत्त्वा अवदत्, भवद्भ्यः एकैकस्मै अपि एकैकं बीजं दीयते मया। तत् कुण्डे आरोप्य सस्यं वर्धनीयं भवद्भिः। यः उत्तमतया सस्यवर्धनं कुर्यात् सः एव मन्त्रिपदाय चोष्यते इति। एकैकस्मै अपि एकैकः कुण्डः अपि तेन दत्तः। 4 अपि तरुणाः बीजं स्वीकृत्य गृहं प्रति गतवन्तः। कुण्डे उत्कृष्टां मृत्तिकां संस्थाप्य तन्मध्ये बीजं स्थापितं तैः। शक्तिवर्धकम् उर्वरकं दत्तं। प्रतिदिनं जलसेचनमपि कृतम्। तेषु 4 सुकीर्तिः अपि अन्यतमः। तेनापि एतत् सर्वं कृतमेव। वर्षम् अतीतम्। 3 युवकाः उत्तमैः सस्यैः युतेन कुण्डेन सह आगताः आसन्। किन्तु सुकीर्तिः सस्यरहितेन कुण्डेन सह ग्लानमुखः सन् उपस्थितः। वृद्धः मन्त्री 4 कुण्डं सकृत् वीक्ष्य सुकीर्तिम् अपृच्छत्, भोः, तव कुण्डः किमर्थं रिक्तः? किं त्वया सस्यवर्धनाय परिश्रमः न कृतः इति। तदा सुकीर्तिः विषादेन अवदत्, मान्यवर, मया श्रद्धया प्रयासः कृतः एव, किन्तु दौर्भाग्यं नाम मह्यं दत्तं बीजम् अङ्कुरितं न जातमेव। अतः मया सस्यवर्धनं कर्तुं न शक्तं। क्षन्तव्यः अहम्। तदा मन्त्री अवदत्, साधु, भवतः सत्यनिष्ठा श्लाघ्या। त्वमेव मन्त्रिपदाय अर्हः इति। प्रवृत्तं सर्वं ज्ञात्वा राजा अपृच्छत्, 3 तरुणाः वर्धितेन सस्येन सह आगताः। सस्यवर्धने तेषां 3 आसीत् विशेषपरिश्रमः। सुकीर्तिः तु सस्यवर्धने असफलः। तथापि तस्मै कथं मन्त्रिपदं दीयेत इति। तदा वृद्धः मन्त्री अवदत्, वस्तुतः मया 4 अपि सिकतासु दग्धं बीजमेव दत्तम् आसीत्। अतः तेषु किमपि बीजम् अङ्कुरितं भवितुं न अर्हेतेव। किन्तु 3 अन्यत् बीजं कुण्डे आरोप्य सस्यं वर्धितवन्तः। सुकीर्तिः तु सत्यनिष्ठः। अतः सः निष्कपटः सन् स्वस्य असाफल्यम् अङ्गीकृतवान्। उन्नते पदे ये तिष्ठेयुः ते सत्यनिष्ठाः स्युः अवश्यम्। तस्मात् मया सुकीर्तिः एव चितः।